ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् अनुकम्पया विभोरवात्सल्येन अद्य पुनरेकवारं वैशाखमासे शुक्लपक्षे प्रतिपत् सोमवासरे एतदनुसारम् एप्रिल् मासस्य 28तमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारम् अस्माभिः मङ्गलाचरणपूर्वकं मङ्गलं कर्तुम् एकः आयासः क्रियते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः कथयन्ति त्रिविधा वासना भवति। तत्र लोकवासना, शास्त्रवासना, देहवासना च। तर्हि एताः तिस्रः शृङ्खलाः सन्ति, अर्थात् अस्माकं जीवनं बध्नाति, शृङ्खलया जीवनं बद्धं भवति। एवं च ज्ञानेन जीवनं मुक्तं भवति। एकः वनगजः भवति, एकः राजगजः भवति। वनगजः वने मुक्तः भवति, राजगजः राज्ये बद्धः भवति। तर्हि अस्माकं स्थितिः राज्ये अस्ति, किन्तु शृङ्खलया वयं बद्धाः। किन्तु यदि शास्त्रस्य यथार्थं ज्ञानं, यथोचितं ज्ञानं, शुद्धं ज्ञानम् अस्माभिः सम्प्राप्यते
चेत् तेन ज्ञानेन शृङ्खलायाः मुक्तिर्भवति। अतः ज्ञानेन मुक्तिः। उपनिषद्वचनमस्ति ऋते ज्ञानान्न मुक्तिः। ज्ञानं विना मुक्तिः नास्ति, किन्तु तद् ज्ञानमस्ति पारमार्थिकं ज्ञानम्। तर्हि अत्र तिस्रः शृङ्खलाः बध्नन्ति। तर्हि अत्र बन्धनात् मुक्त्यै कः उपायः? केन प्रकारेण वयं मुक्ताः भविष्यामः, केनोपायेन? किन्तु तत्पूर्वम् अत्र भगवत्पादाः कथयन्ति यत् इमाः शृङ्खलाः केन प्रकारेण बध्नन्ति। शृङ्खला अस्ति, वयमपि स्मः, किन्तु शृङ्खलया बन्धनं कथं भवति? एवमेव तत्र बन्धनं नास्ति। तत्स्वरूपं प्रतिपादयितुम् अत्र भगवत्पादाः कथयन्ति अग्रिमे श्लोके। संसारकारागृहमोक्षमिच्छोरयोमयं पादनिबन्धशृङ्खलम् वदन्ति तज्ञः पटुवासनात्रयं योऽस्मद्विमुक्तः समुपैति मुक्तिम्। एवं प्रकारेण पद्यं वर्तते। आदौ पदच्छेदः। संसारकारागृहमोक्षम् इच्छोः अयोमयं पादनिबन्धशृङ्खलं वदन्ति तज्ञाः पटु वासनात्रयं यः अस्मात् विमुक्तः समुपैति मुक्तिम्। तर्हि अत्र इदं जगत्, अयं समाजः, अयं संसारः एव कारागृहमस्ति। तर्हि बन्धनेन अस्माकं प्रारम्भः भवति, पश्चात् पुनः परमात्मा एकम् अवसरं ददाति मुक्त्यै। पुनः अस्माभिः बन्धनं प्राप्यते, पुनः तस्मात् बन्धनात् मुक्त्यै अत्र उपायाः शास्त्राधारेण महापुरुषाणाम् अनुभवाधारेण केचन उपायाः अत्र निर्दिष्टाः भवन्ति। तर्हि आदौ वयं मुक्ताः। अस्माकं प्रथमं स्वरूपं किम्? अस्माकं प्रथमा स्थितिः का? तर्हि वयं मुक्ताः। किन्तु केनचित् पूर्वजन्मकारणेन पुनः अस्माकं प्रवेशः भवति मातुः गर्भे। वयं मुक्ताः। आदौ अस्माकं स्वरूपमस्ति मुक्तस्वरूपं। पश्चात् अस्माभिः मातुः गर्भः प्राप्तः, अतः बन्धनं। तत्र नालेन वयं बद्धाः। एकः शिशुः भवति, मातुः गर्भे नालेन सह बद्धः वर्तते, मणिपूरचक्रेण सह बद्धः अस्ति, अतः तद्बन्धनं। पुनः यदा जन्म भवति तदानीं नालच्छेदः भवति, अतः पुनः सा मुक्तिः। किन्तु तद्बन्धनं दृश्यते। नालच्छेदः भवति तदपि दृश्यते, किन्तु संसारं प्राप्य संसारस्य मायया यदा वयं बद्धाः भवामः तद्बन्धनं न दृश्यते, तथापि वयं बद्धाः। आशापाशशतैर्बद्धाः। कारणं तत्र विविधाः इच्छाः भवन्ति। संसारस्य मायाः, मोहः, एतत् सर्वमपि शास्त्रदृष्ट्या बन्धनं। यया मुक्त्या प्रधावन्ति मुक्तास्तिष्ठन्ति पंगुवत् इति उक्तं वर्तते। तर्हि संसारे यदा अस्माकं प्रवेशः भवति, आगमनं भवति, पश्चात् पारिवारिकसम्बन्धाः
किन्तु शास्त्रदृष्ट्या तदुक्तं वर्तते यत्ते सम्बन्धाः सर्वेपि बन्धनानि सन्ति। सर्वेपि सम्बन्धाः सर्वाणि अपि बन्धनानि। तर्हि तस्मात् बन्धनात् अस्माभिः मन्त्रे अपि उच्यते त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। अत्र अमृतात् अमृतं प्रति मां नय। अत्र अमृतः वा अमृतं नाम मोक्षः। यदा अमृतम् इति उच्यते चेत् एकः अर्थः भवति समुद्रमन्थनात् यद् निर्गतं देवैः यत् पीतं तदमृतम्। अमृतम् अर्थात् ज्ञानं, किन्तु अमृतः अर्थात् मोक्षः। तर्हि अत्र उक्तम् इदं जगत् कारागृहं वर्तते। एतस्मिन् जगति यदा अस्माकम् आगमनं भवति पश्चात् बहवः जीवाः तादृशाः सन्ति ये संसारे जगति रममाणाः भवन्ति, भ्रममाणाः भवन्ति, किन्तु विरलाः जीवाः तादृशाः भवन्ति ये जीवाः पुनः संसारं प्रविश्य जगत् सम्प्राप्य पुनः ते विचारयन्ति यदिदानीम् अस्माकं लक्ष्यं मुक्तिः। तर्हि अत्र उक्तं विरलाः जीवाः तादृशाः भवन्ति यत्र मुमुक्षा भवति। मुमुक्षा नाम मोक्षस्य इच्छा। तर्हि संसारं प्रविश्य बह्व्यः इच्छाः भवन्ति, किन्तु तासु सर्वासु इच्छासु श्रेष्ठा इच्छा वर्तते। भवतु सापि एका इच्छा एव अस्ति, किन्तु यदि इच्छा कर्तव्या चेत् उत्तमा इच्छा कर्तव्या इति शास्त्रस्य एकः नियमः। तर्हि सा उत्तमा इच्छा का? तर्हि मोक्षे इच्छा, मोक्षस्य इच्छा, मोक्षे इच्छा, मोक्षाय इच्छा इति मुमुक्षा। उत्तमा इच्छा इयमेव अस्ति। यदिदानीं नूतनं शरीरं प्राप्तव्यं नास्ति इति उत्तमा इच्छा अस्ति। न केवलम् उत्तमा इच्छा, उत्तमोत्तमा इच्छा। न केवलम् उत्तमोत्तमा इच्छा, सर्वोत्तमा इच्छा। न केवलं सर्वोत्तमा इच्छा अपितु उत्कृष्टा इच्छा वर्तते। प्रबला इच्छा इयं भवति तदा संसारात् मुक्तिः, मोक्षस्य इच्छा। तर्हि अत्र तिस्रः शृङ्खलाः सन्ति। ताभ्यः मुक्त्यै कः उपायः? ज्ञानम् एकं साधनं, ज्ञानम् एकः उपायः, ज्ञानम् एकः अवसरः। किं ज्ञानं? पारमार्थिकं ज्ञानं, शुद्धं ज्ञानम्। अहं ब्रह्मास्मि, तत्त्वमसि, प्रज्ञानं ब्रह्म, अयमात्मा ब्रह्म इत्यस्य विषयस्य ज्ञानं। तदेकं साधनं, सः एकः अवसरः। किन्तु संसारे अस्माकम् आगमनानन्तरम् एताः तिस्रः शृङ्खलाः सन्ति। भगवत्पादाः आदौ तद् निरूपयन्ति, एवं च कथयन्ति। लोकवासना, शास्त्रवासना, देहवासना इति तिस्रः शृङ्खलाः सन्ति। किन्तु भगवत्पादाः कथयन्ति इदम् अहं कथयामि इति न, तज्ञाः इति उक्तम्। तज्ञ शब्दः अस्ति मूलतः। तज्ञ बहु उत्तमः शब्दः वर्तते। तत् ब्रह्मतत्त्वं जानाति इति तज्ञः, अर्थात विद्वान्, पंडितः, ज्ञानी इति। किन्तु यथार्थ ज्ञानी, ज्ञानी पुरुषः एकः भवति यथार्थ ज्ञानी पुरुषः, द्वितीयः भवति अयथार्थ ज्ञानी पुरुषः, अर्थात मिथ्या ज्ञानी पुरुषः। ज्ञानमस्ति किन्तु मिथ्या अस्ति, तेन ज्ञानेन कः लाभः?
तर्हि या एका परा विद्या अस्ति, या एका अपरा विद्या अस्ति, किन्तु अपरया विद्या कः लाभः? परा विद्या अपरा विद्या इति द्वे विद्ये मम तनुः इति शास्त्रेषु उक्तं वर्तते। तर्हि अत्र पुनः उक्तं तज्ञाः अर्थात् विद्वांसः कथयन्ति यत् एताः तिस्रः शृङ्खलाः सन्ति, शृङ्खलाभ्यः यः मुक्तः भवति सः मुक्तः मुक्तः वर्तते। अर्थात् लोकवासना नास्ति, शास्त्रवासना नास्ति, देहवासना नास्ति, तादृशः यः पुरुषः अस्ति सः मोक्षमार्गस्य पथिकः अस्ति, सः मोक्षमार्गम् अनुसरति, तस्य यात्रा इदानीं सञ्जाता वर्तते। संसारे त्रिविधाः जनाः भवन्ति। केवलं विषयेषु रममाणाः जनाः, विषयेषु रममाणाः जनाः, परमार्थेन सह सम्बन्धः अपि नास्ति, परमार्थतत्त्वस्य चर्चा अपि नास्ति, विषये एव निमग्नाः सन्ति इति। द्वितीयपङ्क्तौ आगच्छन्ति यैः पारमार्थिकी यात्रायाः प्रारम्भः कृतः वर्तते, अर्थात् कः मोक्षः, मोक्षप्राप्त्यै कः उपायः, केन मार्गेण गन्तव्यं, तदर्थं के साहाय्यं कुर्वन्ति, तदर्थं के सहायकाः, तदर्थं कः पुरुषार्थः अपेक्षितः, एवं प्रकारेण ज्ञात्वा ये यात्रायाः प्रारम्भं कुर्वन्ति ते भवन्ति साधकाः। एवञ्च विषयेषु येषां प्रवृत्तिः नास्ति, मोक्षमार्गस्य यात्रा प्रारब्धा इति न, अपितु सा यात्रा परिपूर्णा जाता, एवं च तत्स्थानं प्राप्य तत्र उपविष्टाः सन्ति। केवलं संसारेण सह सम्बन्धः नास्ति, यात्रा अपि परिपूर्णा, या यात्रा भगवत्पदं प्रापयति, या यात्रा मोक्षमार्गं प्रापयति, सा यात्रा यदा भवति तदानीम् अवस्था भवति साधकस्य। किन्तु सा यात्रा यदा पूर्णा भवति, श्वासाः अवशिष्टाः सन्ति, इच्छाः न सन्ति, एवं च मोक्षमार्गे प्रवृत्तिः पूर्णतया पूर्णनिष्ठया कृता वर्तते, एवं च स्थानं प्राप्य तत्र उपविष्टाः सन्ति, अर्थात् ते सिद्धपुरुषाः। त्रिविधाः जनाः भवन्ति, विषयपरायणाः, मोक्षमार्गस्य पथिकाः, एवं च सिद्धपुरुषाः। तर्हि के सिद्धपुरुषाः? विषयेषु येषां प्रवृत्तिः नास्ति, यात्रा येषां पूर्णा जाता वर्तते, एवं च पुनः ते केवलं प्रतीक्षपादपांसवः सन्ति, अर्थात् यात्रां पूर्णां कृत्वा ते उपविष्टाः सन्ति। इदानीं यदा कदापि भगवतः सन्देशः आगच्छति, एवं च सः माम् आह्वयति, एवं च सामीप्यमुक्तिं, सायुज्यमुक्तिं, सारूप्यमुक्तिं, सालोक्यमुक्तिं, साष्टिं यां कामपि मुक्तिं प्रददाति, तदर्थमहं सन्नद्धः अस्मि, सिद्धः अस्मि, प्रतीक्षायाम् अस्मि, तदर्थमेव इदानीम् एते श्वासाः चलन्ति, अन्यत् किमपि प्रयोजनं नास्ति। एवं प्रकारेण ये उपविष्टाः सन्ति ते सिद्धपुरुषाः सन्ति, अर्थात् विषयपुरुषाः, साधकपुरुषाः, सिद्धपुरुषाः। एवं प्रकारेण त्रयः जनाः, त्रयः जीवाः, त्रिप्रकारकाः संसारे जीवाः भवन्ति, मनुष्यरूपेण ते विचरन्ति। तर्हि अत्रापि भगवत्पादैः उक्तं यद् विद्वांसः कथयन्ति यत् एताभ्यः वासनाभ्यः ये मुक्ताः सन्ति ते मोक्षमार्गस्य अनुयायिनः पथिकाः सन्ति। आदौ अनुष्टुप् छन्दसि उक्तं भगवत्पादैः यत् तिस्रः वासनाः सन्ति। अत्र पुनः एतस्मिन् श्लोके भगवत्पादैः उक्तं यत् इदं बन्धनं वर्तते,
शृङ्खलया अन्यत् किं भवति? बन्धनं भवति। यदि भवद्भिः शृङ्खला बहु ध्यानेन दृष्टा भवति चेत् शृङ्खलायामपि लघु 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 बन्धनानि भवन्ति। सम्पूर्णया शृङ्खलया तु बन्धनं भवत्येव, किन्तु तस्यां शृङ्खलायाम् अपि लघु लघु बन्धनानि भवन्ति। अत्र भगवत्पादैः एतदेव उक्तं यद् लोकवासना, देहवासना, शास्त्रवासना इति तिस्रः वासनाः, एताभिः वासनाभिः मनुष्यः वस्तुतः आक्रन्दनं करोति, आक्रन्दति मनुष्यः, किन्तु सः तथा विचारयति यद् इदं मम आक्रन्दनं नास्ति अपितु मम विलासः अस्ति। सः तथा विचारयति। न्यायदर्शने विविधानि दुःखानि निरूपितानि सन्ति। तेषु दुःखेषु एकं दुःखं सुखमप्यस्ति। तर्हि संसारे सुखे अपि दुःखम् इति विरलाः पुरुषाः जानन्ति। अत्र भगवत्पादाः तत् कथयन्ति यत् भवतु अत्र एतस्मिन् श्लोके एकः शब्दः प्रयुक्तः वर्तते। सः शब्दः अस्ति अयोमयम्। द्वितीयचरणस्य प्रथमः शब्दः अयोमयम्। तर्हि अयोमयम् अर्थात् लोहमयम्। अय शब्दस्य अर्थः भवति लोहः। एकः धातुः अस्ति। अयोमयम् अर्थात् लोहमयम्। इयं शृङ्खला लोहमयी अस्ति। तर्हि सामान्या इयं शृङ्खला नास्ति। तस्मात् वा तस्याः शृङ्खलायाः मुक्तिः अपेक्षिता वर्तते चेत् तदनुसन्धाने काचिद् विशिष्टा प्रवृत्तिः कर्तव्या भवति। अत्र तु कुत्र प्रवृत्तिः कर्तव्या इति वयं न जानीमः। कारणं शङ्काभिः सर्वमाक्रान्तं जलमन्नं च भूतले प्रवृत्तिः क्वनु कर्तव्या जीवितव्यं कथं नु वा। शङ्काभिः इदम् आक्रान्तं वर्तते। जलम् अन्नं यत्किमपि संसारे जगति समाजे यत्किमपि अस्माभिः अवलोक्यते सर्वेषु स्थानेषु काचिद् शङ्का समुत्पद्यते। तर्हि अत्र उक्तं प्रवृत्तिः क्वनु कर्तव्या, कुत्र प्रवृत्तिः कर्तव्या, एवं च जीवितव्यं कथं नु वा। किन्तु भगवत्पादाः अत्र कथयन्ति, मनीषिणः कथयन्ति यत् एतासां शृङ्खलानाम् एकवारम् आदौ ज्ञानं भवतु, पश्चात् निवारणोपायाः के सन्ति तद्ज्ञानं भवतु। तादृशं ज्ञानं प्राप्यते। तद्ज्ञानाय यदि अस्माकं प्रवृत्तिः भवति, अत्र भगवत्पादैः उक्तं स एव मोक्षः, सा एव मुक्तिः। अहं मोक्षविषये ज्ञातुम् इच्छामि, सः अपि एकः मोक्षः इति अत्र उक्तम्। सोऽपि मोक्षः, सापि मुक्तिः। विविधविषयेषु अस्माकं प्रवृत्तिः भवति। यदि इदं विमानं केन प्रकारेण आकाशमार्गेण उड्डयति, इदं यानं केन प्रकारेण चलति, एतादृशं विशालं भवनम्, उत्तुङ्गं भवनं केन प्रकारेण सः निर्माति, इदं यन्त्रं केन प्रकारेण विविधेषु स्थानेषु ये जनाः उपविष्टाः सन्ति तैः सह सम्पर्कं कारयति, एतादृशी जिज्ञासा भवति। वस्तुतः इयं जिज्ञासा नास्ति। शास्त्रे जिज्ञासा शब्दः प्रयुक्तः वर्तते, किन्तु ईश्वरः कीदृशः, मोक्षः कीदृशः, आत्मा कीदृशः, एतत्त्रयं ज्ञातुं यदा अस्माकं प्रवृत्तिः भवति तदानीमेव जिज्ञासा शब्दस्य प्रयोगः भवति। अन्यथा जिज्ञासा शब्दस्य प्रयोगः न भवति। पारमार्थिकं ज्ञानं ज्ञातुं यदि इच्छा भवति, यदि मतिः भवति, यदि प्रवृत्तिः भवति चेत् सा जिज्ञासा अस्ति। किन्तु अयम् इक्षुदण्डः
एतस्माद् यन्त्रात् निर्गच्छति एवं च साक्षात् रसः प्रवहति केन प्रकारेण इदं कार्यं भवति तद् ज्ञातुं यदि प्रवृत्तिः भवति चेत् सा जिज्ञासा नास्ति। अस्माभिः तत्र जिज्ञासा शब्दस्य प्रयोगः क्रियते किन्तु वस्तुतः सा जिज्ञासा नास्ति। जिज्ञासा भवति पारमार्थिकी। पारमार्थिकी यदि मनुष्यः विचारयति यद् समुद्रे बहु जलम् अस्ति किन्तु अयं सूर्यः केन प्रकारेण समुद्रात् जलं स्वीकरोति एतादृशी कदाचित् प्रवृत्तिः भवति। एतादृशः यदि कदाचित् विचारः आगच्छति चेदपि सा जिज्ञासा इति वक्तुं शक्यते। कारणं तत्र पारमार्थिकं रहस्यम् एकं तत्र निहितं वर्तते। कारणं तेन उदाहरणेन अस्माभिः अन्यद् ज्ञेयमस्ति यद् आकाशात् पतितं तोयं यथा गच्छति सागरम्। सर्वदेव नमस्कारः केशवं प्रति गच्छति। तर्हि एतस्मिन् श्लोके एकं यद् उदाहरणं दत्तं तत् प्रत्यक्षमस्ति किन्तु द्वितीयं यद् उक्तं तत् परोक्षमस्ति। आकाशात् जलं पतति तद् दृश्यते, समुद्रं प्रति गच्छति तदपि दृश्यते किन्तु तद्वदेव अस्माभिः यत्र कुत्रापि नमस्कारः क्रियते किन्तु सः नमस्कारः भगवतः विष्णुपदं भगवद्विष्णोः पदं प्रापयति तद् न दृश्यते। तद्वत् तत्रापि पारमार्थिकी काचित् योजना वर्तते। तां योजनां ज्ञातुं यदि अस्माकं प्रवृत्तिः भवति चेत् सा जिज्ञासा इति वक्तुं शक्यते। कथनस्य इदं तात्पर्यं। किन्तु शास्त्रेषु उक्तम् आत्मतत्त्वं किं, गुरुतत्त्वं किं, शास्त्रतत्त्वं किं, ब्रह्मतत्त्वं किम् एतस्मिन् विषये यदा ज्ञातुं मोक्षमार्गः कः, एतेषु विषयेषु यदा अस्माकं प्रवृत्तिः भवति, एतेषु विषयेषु यदा अस्माकं ज्ञातुं तीव्रा झङ्खना भवति वा भावना भवति तस्मिन् समये जिज्ञासा इति वक्तुं शक्यते। उत्कट इच्छा किन्तु पारमार्थिकी। उत्कट इच्छा अस्ति किन्तु पारमार्थिकी अस्ति इति तज्ञाः अर्थात् विद्वांसः कथयन्ति। अहं मोक्षस्य अधिकारी अस्मि वा न इति अहं न जानामि किन्तु मोक्षमार्गे मम प्रवृत्तिः अस्ति। मोक्षशब्दः मह्यं रोचते। शास्त्रेषु बहुधा तस्य महिमा गीतः अस्ति। अतः सः मोक्षः कः, सा मुक्तिः का, किं मुक्तेः स्वरूपं, कः मोक्षः, कश्च उपायः, का च यात्रा, किं च मया कर्तव्यं, तदर्थं का प्रवृत्तिः। एतस्मिन् विषये यदा वयं प्रवृत्ताः भवामः तस्मिन् समये शृङ्खलाभ्यः मुक्तिः इति प्रथमं सोपानम्। इदानीमपि अस्माभिः न शृङ्खलाः सर्वाः अपि त्यक्ताः किन्तु यात्रायाः प्रारम्भो जातः इति कृत्वा शनैः शनैः यथा कंसस्य कारागृहे वसुदेवः देवकी शृङ्खलया एतौ द्वौ बद्धौ स्तः किन्तु यदा ब्रह्मतत्त्वप्राप्तिः सञ्जाता एवमेव शृङ्खलाभ्यः वा शृङ्खलायाः मुक्तिः। अयं वासुदेवः पुनः स्वमस्तके भगवन्तं श्रीकृष्णं बालमुकुन्दं संस्थाप्य येन मार्गेण गच्छति तत्र सर्वेपि मध्ये मध्ये ये अवरोधाः आसन् ते स्वयमेव नष्टाः भवन्ति। तत्र सहजतया मार्गः भवति। किमर्थं मोक्षस्य उत्कट इच्छा भवति चेत् मार्गाः शनैः शनैः स्वयं आगत्य मिलन्ति। यदत्र आगच्छन्तु प्रकृतिः तत्र साहाय्यं करोति किन्तु यदा उत्कट इच्छा भवति मोक्षस्य चेत् मार्गाः अपि भवन्ति। अस्माभिस्तु केवलं सः एकः मनोरथः कर्तव्यः। कः सः मनोरथः कर्तव्यः? तर्हि मोक्षस्य इच्छा अस्ति, अन्या इच्छा नास्ति, प्रबला इच्छा वर्तते इति भावः एकः मनसि दृढः कर्तव्यः। तेन भावेन एतस्याः यात्रायाः प्रारम्भो भवति। भगवत्पादाः अत्र कथयन्ति यदि मनुष्यः मनीषिणः कथयन्ति यदि एताः शृङ्खलाः अस्माभिः त्यक्ताः चेत् साक्षात् मोक्षमार्गः एव अस्ति।
ज्ञानं भवेत् चेत् तेन ज्ञानेन किं भवति? यद् इदानीं शृङ्खला नास्ति एतदपि ज्ञानम्। इदानीं वयं मुक्ताः, वस्तुतः वयं मुक्ताः, न केनापि वयं बद्धाः, तथापि अस्माभिः मोक्षस्य अनुभूतिः न क्रियते, अपि तु संसारस्य बन्धनम् अनुभूयते। कुत्रचित् गन्तव्यं, कुत्रचित् मेलनीयं, कुत्रचित् कार्यं साधनीयम्, एतत् सर्वं यदि तत् पारमार्थिकं यदि किमपि कर्तव्यं चेदपि तत्र अस्माभिः बन्धनम् अनुभूयते। कस्य? संसारस्य। बन्धनानुभूतिः यावत् कालपर्यन्तं भवति तावत् कालपर्यन्तं वयं शृङ्खलया बद्धाः। किन्तु अहं मुक्तः अस्मि, अहं स्वतन्त्रः अस्मि, अहम् ईश्वरस्य उत्तमः अंशः अस्मि, मोक्षे मम अधिकारः अस्ति, इदं मम स्वातन्त्र्यं वर्तते। पारतन्त्र्यं तु अस्माभिः स्वीकृतं, परमात्मना तु स्वातन्त्र्यं प्रदत्तं। यथा आकाशे सर्वेपि पक्षिणः स्वेच्छया उड्डयन्ति, यथा मत्स्याः सर्वेपि समुद्रे स्वेच्छया तरन्ति, तद्वत् संसारे वयमपि स्वेच्छया निजेच्छया पारमार्थिकदृष्ट्या मोक्षप्राप्त्यै यत्र यत्र अस्माकं विहारः आवश्यकः तत्र तत्र अस्माभिः यदि विहारः क्रियते चेत् इयम् एव स्वतन्त्रता, मोक्षमार्गस्य इयमेव यात्रा इति वक्तुं शक्यते। किन्तु अस्माभिः स्वतः एव बन्धनं स्वीकृतं वर्तते, यत् एतस्य बन्धनम्, एतत् क्षेत्रस्य बन्धनम्, अत्र अस्माभिरेव काचित् मर्यादा निर्मिता वर्तते। तेन कारणेन वयं बद्धाः। तर्हि अत्र भगवत्पादाः कथयन्ति यत् मनीषिणः अर्थात् तज्ञाः विद्वांसः कथयन्ति यदा शृङ्खलाभ्यः मुक्तिः स एव मोक्षः, सा एव मुक्तिः इति उक्तं। समुपैति मुक्तिम्, अत्र समुपैति इति शब्दः प्रयुक्तः वर्तते। सम्यक् प्रकारेण शनैः शनैः सह मुक्तिं प्राप्नोति। यथा शनैः शनैः सह बन्धनात् मुक्तः भवति तद्वत् सः शनैः शनैः मुक्तिं प्राप्नोति। क्रममुक्तिः भवति एका, द्वितीया सद्यो मुक्तिः भवति। तर्हि विविधासु योनिषु यात्रां कृत्वा यदि मनुष्यः मुक्तः भवति चेत् क्रममुक्तिः। किन्तु यः देहः इदानीम् अस्माभिः सम्प्राप्तः साक्षात् एतस्मात् देहात् मुक्तिः। इदानीम् अन्यस्य देहस्य आवश्यकता नास्ति, अन्या काचित् यात्रायाः आवश्यकता नास्ति, एवं च एतस्मात् देहात् एव साक्षात् सः मुक्तः भवति चेत् सद्यो मुक्तिः। न 84 लक्षपरिमिताः याः योनयः सन्ति तासु सर्वासु योनिषु यात्रां कृत्वा तत्र तत्र कः स्वादः परमात्मना स्थापितः तस्य स्वादस्य रसास्वादं कृत्वा अन्ते अहं मोक्षेच्छां धारयिष्यामि इति भावः आगच्छति चेत् सा क्रममुक्तिः वर्तते। मनुष्यः कदाचित् विचारयति अत्र इयं मक्षिका उड्डयति, तर्हि केन प्रकारेण एतस्याः मक्षिकायाः जीवनं भवितुमर्हति? तर्हि तत्र जिज्ञासा भवति चेत् परमात्मा विचारयति यदि मक्षिकायां तव रुचिः वर्तते, यदि इयं केन प्रकारेण कार्यान्विता भवति, कियद् आयुः, कीदृशः एतस्याः मक्षिकायाः संसारः, कीदृशाः एतस्याः मक्षिकायाः सर्वेपि परिवारजनाः, एतत् सर्वं यदि ज्ञातुं तव इच्छा अस्ति चेत् एकवारं त्वं मक्षिका भव, पश्चात् तद् ज्ञानं प्राप्य पुनः अग्रसारितो भव। पश्चात् सा मक्षिका पुनः विचारयति यदिदानीं विविधाः याः योनयः सन्ति तासु सर्वासु योनिषु अपि परमात्मना यदेकं तत्त्वं स्थापितं वर्तते तत् तत्त्वं ज्ञातुं यदि इच्छा भवति चेत् मुक्तिः। किन्तु मक्षिकायाः देहः कीदृशः स्यात्, कूर्मस्य देहः कीदृशः स्यात्, मत्स्यस्य देहः कीदृशः स्यात्, एतेषां सर्वेषां जीवानां जीवनं कीदृशं स्यात्, तस्मिन् विषये यदि ज्ञातुं प्रवृत्तिः भवति चेदातौ अस्माभिः तानि शरीराणि धर्तव्यानि भवन्ति। पश्चात् पुनरेकवारं मानवदेहः, पश्चात् तस्मिन् मानवदेहे मोक्षेच्छा, पश्चात् पुनः मोक्षः इति क्रममुक्तिः। किन्तु न सर्वेपि जीवाः परमात्मना भवतु उत्तमाः रचिताः सन्ति, उत्तमाः जीवाः सर्वेपि, सर्वाः अपि योनयः उत्तमाः सन्ति, गर्दभः अपि उत्तमः, वानरः अपि उत्तमः,
सर्वेपि जीवाः उत्तमाः, तत्र मम प्रवृत्तिः नास्ति, तत्र मम जिज्ञासा नास्ति। किन्तु इदानीम् इयम् एका शृङ्खला, यया शृङ्खलया यदि अहं मुक्तः भवामि, यस्याः शृङ्खलायाः यदि अहं मुक्तः भवामि, अत्र यस्याः शृङ्खलायाः इति पञ्चमी एकवचनं तद्मनसि धर्तव्यं। तर्हि एवं प्रकारेण यदि मनुष्यः विचारयति चेत् सः शनैः शनैः मोक्षमार्गं प्राप्य पुनः तत्र प्रतीक्षायां भवति। इदानीं यदा कदापि अवसरः मिलति, प्रतिश्वासे सविश्वासं शिवं स्मर दिने दिने, पुनश्वासेन विश्वासः आगमिष्यति वा न वा पुनश्वासेन विश्वासम् आगमिष्यति वा न वा। तर्हि अत्र प्रतिश्वासम् अस्माभिः भगवद्भजनं विधीयते चेत् मोक्षस्य द्वाराणि स्वयमेव उद्घाटितानि भविष्यन्ति इति अत्र एकं कथनस्य तात्पर्यं। तर्हि मुक्त्यै सर्वप्रथमः उपायः कः? तर्हि उक्तम् अत्र याः तिस्रः शृङ्खलाः प्रदर्शिताः, निगदिताः, प्रोक्ताः, कथिताः सन्ति, ताभ्यः शृङ्खलाभ्यः मुक्तिः इति प्रथमा मुक्तिः। यथा श्रीमद्भागवत महापुराणे 11 स्कन्धे मुक्तिस्तः एका मुक्तिः वर्तते जीवमुक्तिः, द्वितीया मुक्तिः वर्तते ब्रह्ममुक्तिः। प्रथम 11 स्कन्धे 31 अध्यायाः सन्ति। प्रथम अध्यायात् आरभ्य 39 अध्यायपर्यन्तं जीवमुक्तेः कथनं वर्तते। एवं च अन्तिमौ 2 अध्यायौ अर्थात् ब्रह्ममुक्तिः 30 एवं च 31तमः इति 2 अध्यायौ ब्रह्ममुक्तिः। तत्पूर्वं ये अध्यायाः सन्ति ते जीवमुक्तिः। तर्हि एवं प्रकारेण तत्र मुक्तिविषये मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। 11 स्कन्धे या मुक्तिलीला दर्शिता वर्तते तस्याः मुक्तेः आदौ एव द्वितीय स्कन्धे 10मे अध्याये लक्षणं प्रदत्तं यद् मुक्तिः अर्थात् किम्। तर्हि मुक्तिः अर्थात् किम् इति अत्र अहं कथयामि, सावधानेन एतत् श्रोतव्यम्। श्रीमद्भागवत महापुराणे भगवान् वेदव्यासः कथयति, वस्तुतः ब्रह्मा कथयति नारदमुद्दिश्य, किन्तु समाधिभाषा वर्तते इति कृत्वा आदौ वेदव्यासेन उच्यते किं मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। मम अन्यानि रूपाणि न सन्ति, चिदानन्दरूपः शिवोऽहं शिवोऽहम् इति वास्तविकरूपेण मम स्वरूपम् अस्ति। एतादृशं ज्ञानं मुक्तिर्हित्वा अन्यथा रूपम् अर्थात् अन्यानि शरीराणि न धर्तव्यानि सन्ति, तत्र मया जिज्ञासा न कर्तव्या वर्तते, तत्र मया न गन्तव्यं। भवतु यादृशी तादृशीरपि सा योनिः भवतु, किन्तु मया तत्र न गन्तव्यम् अस्ति। स्वरूपेण व्यवस्थितिः। इदानीं मया यद् शरीरं प्राप्तं वर्तते, एतस्मिन् शरीरे परमात्मना यद् आत्मतत्त्वं प्रदत्तं वर्तते तद् आत्मतत्त्वं कीदृशमस्ति तद् मया ज्ञेयमिति मम परमं चरमं लक्ष्यमस्ति। इयमेव मुक्तिः, इयमेव मुक्तिलीला इति अत्र भगवत्पादाः अपि तज्ञाः विद्वांसः पंडिताः मनीषिणः एवं प्रकारेण निगदन्ति, कथयन्ति, वदन्ति इति भगवत्पादाः निरूपयन्ति। अत्र कथनस्य इदमेव तात्पर्यं वर्तते, अतः अस्माभिः तत् श्रोतव्यं। मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। अस्तु, कालः सञ्जातः। 2 श्लोकाभ्यां सत्रमिदमस्माभिः पुनः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ